श्री श्रीमते रामानुजाय नमः वञ्जुलवल्ली वासुदेव विग्रह पक्षिनुते कमलालयके करुणाजलते कलवञ्जुलवल्लिदवाङ्ग्रयोगम् चरण प्रवृणे परिपाल उबलाकृति के विनता तन ये निज वाघ तदता सहता चतुरान नवाघरता सुरते प्रमणम तदतीं प्रवृणे चरणम इव वायुसुदो विनता तनुजः तव ता समिहा तनुते स्म परम् पद्ययोगकृति त्वितितं परथम् त्वमताः करुणाम् गुरु मे स तदा मणिमौक्तिकधिरविकाररथे सुभवञ्जुलवल्लिकृ वसधे बधयोपधितं तनयं तवहे परिपालय मा महतिं कमले कमले कमलालय वासरथे गरुडे मगतिं बुबले करुणाम् तदतीमनिसं कलये कृतये मम रक्षणमातनुताद्भवति परिपूर्णदया प्रतितो भगवान् दवभाणिदलं परिगृह्य रमे अवने चरणं परिदुस्तरसे यदि ते वचनं सखदं जगिता अहिमञ्जुलवल्लिपदेस्तव मां धनुजं युवयोः पदिदं पदयोः जगितात्सदं गरुडां चत्रुधम् अहिमेघमसौ कृधवान् किपुरा ഗഹേരതി സീ ഉപ്പലേന സമേ ചരണൗ ഭജതി മൈലാളമേഷ തധം ന വിപുഗുറസ്തവധിവിരമേ അഥ സോളപതി പരിപാ परकालगवेः प्रदितं यश सायमेष कदं सगलं क्षणतो जगितान न बधिर्विमुहो मयि चे न शीला गरुडेह्यु वगत कमितोस्तव मञ्जुलवल्लि भवेत् मनसि दि सदं विशदं कदयिः परिपालयतातिथिः कमले इति वासुदेव प्रभृतिः समाप्ता